अध्ययनम् अध्यापनं च अस्माभिः क्रियते। तस्मात् यः क्रमः तत्र आदृतः अस्ति, यश्च समयः तत्र उल्लिखितः अस्ति, एकः षड्वर्षात्मकः कालः, स एव कालः अस्माभिः अत्र स्टैण्डर्ड् रूपेण स्वीक्रियते। तावता काले तत्र निर्दिष्टाः ये ग्रन्थाः तेषां सर्वेषां ग्रन्थानां पाठनम् अस्माभिः छात्रस्य कृते क्रियते। ये तु पार्ट टाइम रूपेण अत्र प्रवेशम् इच्छन्ति, संपूर्ण समयदानं येषां न संभवति, तेषां कृतेपि पाठनम् अस्माभिः क्रियते। परन्तु वैलक्षण्यं किं भवति, अयं यः समयः अस्ति सः समयोऽपि शास्त्राध्ययने कारणीभूतः वर्तते। यावान् अधिकः कालः अस्माभिः शास्त्राध्ययने दीयते तावत् अधिकं तस्मिन् विषये गूढम् अस्माभिः ज्ञातुं शक्यते। अतः ये प्रतिदिनं किञ्चित् समयम् अत्र शास्त्रे दातुं समर्थाः सन्ति, शास्त्राय दातुं समर्थाः सन्ति, तेषाम् अपि विभागद्वयं सम्भवति। ये प्रतिदिनं कञ्चन कालम् अत्र यच्छन्ति, ये च सप्ताहे कञ्चन कालम् अत्र यच्छन्ति। श्रमः कः भवति अत्र? सम्पूर्णं समयः यैः दीयते ते यावत् गूढम् अथवा यावत् निष्कृष्टं कञ्चन विषयं जानन्ति तावान् निष्कर्षः तावता काले अन्यैः कर्तुं न शक्यते इत्येतावानेव श्रमः। परन्तु यो यः विषयः संपूर्ण समयदातृभिः पठ्यते सः सर्वोऽपि विषयः एतेभ्यः अपि पाठ्यते, तस्य आयासः अस्माभिः क्रियते। तस्मात् यो यः विषयः, यो यः ग्रन्थः संपूर्ण समयदात्रा पठितः स एव ग्रन्थः तत्रत्यः सर्वोऽपि विषयः किञ्चित् समयदात्रापि पठितुं शक्यते इति अस्माकं तदर्थम् आयासः वर्तते। तदपेक्षया न्यूनः ये साप्ताहिकम् अथवा सप्ताहे द्विवारं वा त्रिवारं समयं यच्छन्ति तैः पठितुं तेषां कृते भवति। तर्हि विषयाः सर्वैः अवगम्यते, विषयाणां बोधनं सर्वेभ्यः क्रियते, बोधनरीतिः परं भिन्ना भिन्ना भवति। तस्मात् यावान् अर्थः संपूर्ण समयदात्रा अवगतः अस्ति तदपेक्षया किञ्चित् न्यूनता अन्यस्य स्यात्, तदपेक्षयापि किञ्चित् न्यूनता यः साप्ताहिकं पठति तस्य कृते स्यात्। इदं च केवलं पार्ट टाइम फुल टाइम इति विषये एव अस्ति। तृतीयः यः अस्माकं विभागः अस्ति शास्त्र बेसिक प्रारंभिकं सर्वशास्त्र प्रवेशः इति, तत्र तु इयं परीक्षा रीतिः अस्माभिः नाद्रियते। अयं भागः तत्र न पाठ्यते, परन्तु चतुर्णां शास्त्राणां सर्वेषाम् इति प्रकृते चत्वारि शास्त्राणि स्वीकृतानि, तेषां शास्त्राणां यः प्रारंभिकः ग्रन्थः अस्ति, यदाकरे उक्तमस्ति तदेव सुलभरीत्या यत्र प्रतिपादितमस्ति अथवा यादृशं प्रतिपादनं संभवति तादृशं प्रतिपादनम् अस्माभिः क्रियते। यथा न्यायशास्त्रे तर्कसंग्रह ग्रन्थः वर्तते, यत् तर्कशास्त्रस्य यत् विवक्षितमस्ति, येन क्रमेण विवक्षा अस्ति विषयस्य, सः क्रमः एवञ्च स एव विषयः सुलभरीत्या बालानां कृते तर्कसंग्रह ग्रन्थे उक्तः वर्तते। अतः ये तर्कशास्त्रे प्रवेशम् इच्छन्ति येषां तत्र निगूढविषयेषु आग्रहः नास्ति तेषां कृते तर्कसंग्रहः पाठ्यते। वेदान्तशास्त्रे च वेदान्तप्रसिद्धाः याः प्रक्रियाः, यथा प्रत्यक्षप्रक्रिया, पश्चात् शाब्दबोध प्रक्रिया, उपमान प्रक्रिया, अनुमान प्रक्रिया, प्रयोजनं किं, विषय विभागः कथं भवति इत्यादि ये विषयाः सन्ति तत्र तत्र प्रतिपादिताः सन्ति, ते ततः चित्वा एकं पाठं कृत्वा
प्रत्येकं पाठम् एकैकः विषयः मासत्रयपर्यन्तं वेदान्तस्य प्रारम्भिकग्रन्थरूपेण पाठ्यते इति न्यायस्य एवञ्च वेदान्तशास्त्रस्य प्रारम्भिकग्रन्थपठने अस्माकं पाठनं व्यवस्था वर्तते। तस्मात् यः सम्पूर्णसमयदाता अस्ति सः तत्र तत्र परीक्षाप्रणालीषु प्रविश्य ताः परीक्षाः उत्तीर्य इतः एकं शास्त्रं सम्पूर्णम् अध्येति, एकं कोर्स सः पूरयति। ये तु अत्र असमर्थाः तेषां कृते यदि यदि सामर्थ्यं वर्तते, परीक्षादानं यदि संभवति तर्हि स्वागतार्हः एते। तेषां परीक्षा प्रणाल्यां प्रवेशः अस्माभिः कार्यते। यदि प्रसिद्ध परीक्षासु प्रवेशः न संभवति तावतापि अन्याः परीक्षाः अपि सन्ति, याः एतावता न प्रसिद्धाः तादृश्याः बह्व्यः परीक्षाः सन्ति। तासु परीक्षासु तेषां प्रवेशनं भवति। ये च प्रारम्भिकं कोर्स ये पठन्ति तेषां कृते तु अत्रैव गुरुकुले एव परीक्षाणाम् आयोजनं भवति। तस्य प्रमाणपत्रमपि पृथक् पृथक् दीयते। तथा च ये यद्यत् कोर्स समापयन्ति तेषां कृते तत् पृथक् पृथक् प्रमाणपत्रमपि दातव्यम् इति अस्माकम् एतावता चिन्ता वर्तते। तदग्रे निश्चित्य अस्माभिः उच्यते कथं भवति इति। तर्हि पाठनपद्धति विषये एकम् उक्तं, परीक्षा विषयेपि अन्यत्। तृतीयमस्ति सभा। अयं विषयः सभा अथवा सदस् इति यत् प्रसिद्धमस्ति तद्विषये। अत्र काञ्चीपुरे प्रति गुरुवासरम् एका सभा भवति। तस्मात् अत्र यः स्थित्वा पठति सः सतिसम्भवे तस्यां सभायां प्रविशति, तस्य तत्र प्रवेशः भवति। पश्चात् अत्र परितः यानि गुरुकुलानि सन्ति तैः सह योजयित्वा प्रतिमासम् एका सभा आयोजनीया इति अस्माकं चिन्ता वर्तते। तस्यां सभायाम् अत्र यः तिष्ठति तस्य प्रवेशः अवश्यं भवति। ये च अन्य प्रणाल्यां प्रविष्टाः सन्ति तेषां सतिसम्भवे प्रवेशः तत्र भवति। ये च प्रारम्भिकं केवलं पठन्ति तेषां कृते अन्या एका सभा आयोजनीया। यतः प्रारम्भिकं ये पठन्ति तेषां विभागाः कर्तव्यः इति अस्माकम् इदानीं चिन्ता वर्तते। यतः यावन्तः न्यूनाः जनाः एकस्मिन् बैच मध्ये भवन्ति तावद् अस्माकं पाठने सौलभ्यं भवति, किञ्च तावान् अधिकः समयः अस्माभिः तस्य छात्रस्य कृते दातुं शक्यते। अतः ये प्रारम्भिकं पठन्ति तेषां कृतेपि प्रतिमासम् अथवा यथासम्भवं सभानाम् आयोजनम् अस्मत्पक्षतः भवति। यदि अन्यत्रापि सभाः वर्तन्ते तत्र यदि ते प्रवेशार्हाः तेषां तत्रापि प्रवेशनम् अस्माभिः कार्यते। तस्मात् कालः, तदनुसारेण पठनं, पाठनं, परीक्षाः, सभाः इति एवं सर्वम् एकं छात्रम् उद्दिश्य अस्माभिः चिन्तितं वर्तते। इतः परं विद्याधीशमहोदयाः व्याकरण मीमांसाशास्त्रयोः विषये बोधयन्ति। प्रणामः। नमांसि। तत्र एतावत्पर्यन्तं न्यायस्य वेदान्तस्य च के ग्रन्थाः इति निरूपितम्। तत्र अनया एव रीत्या मीमांसा अत्र न चलति, परं मीमांसायाः केवलं प्रमेयपाठमात्रमेव अत्र क्रियमाणं वर्तते। शास्त्र बेसिक्स् इति यत् कोर्स् अस्ति तत्र तद् न्यूनमस्ति इति कृत्वा तदादौ उक्त्वा समापयामि। तत्र शास्त्र बेसिक्स् मध्ये मीमांसायाः पाठः इति यः पाठः सः मानमेयोदयग्रन्थानुसारेण भवति। तस्मिन् ग्रन्थे यथा तर्कशास्त्रे पदार्थनिष्कर्षार्थं सुलभरीत्या तर्कसङ्ग्रहः आरब्धः अस्ति, तया एव रीत्या अत्र सुलभतया मीमांसा प्रक्रिया निरूपणाय अयं मानमेयोदयः इति कश्चित् ग्रन्थः नारायणभट्टैः विरचितः वर्तते। सः ग्रन्थः अत्र शास्त्र बेसिक्स् इति यत् कोर्स् वर्तते तस्मिन् पाठ्यते। सा अपि
अधुना शास्त्रारम्भकर्तॄणां कृते काचित् सभा आयोज्यते इति राघवाचार्यैः उक्तं, तत् दत्तानुभवाचार्यैः। तत्र तस्यापि तस्यापि विषयस्य वचने अनुवादकरणे वा अवकाशः भवति। अधुना व्याकरणविषयं यदा पश्यामः तदा तत्रापि प्राचीनमतं नवीनमतम् इति भेदद्वयं। तत्र प्राचीनाः नागेशादिग्रन्थाः इत्युच्यन्ते, भाष्यादिग्रन्थाः। किञ्च नवीनग्रन्थः इत्युक्तौ अधुना प्रमेयग्रन्थाः, यथा सिद्धान्तकौमुदी एका जाता, लघुसिद्धान्तकौमुदी एका जाता, तादृश सः भवति नवीनग्रन्थः सिद्धान्तकौमुदी इति। अतः अत्रापि प्राचीन नवीनयोः उभयोरपि मतयोः अत्र वास्तविकः मतभेदो नास्ति, परं प्राचीनमतमपि पाठ्यते, नवीनमतमपि पाठ्यते। ये पार्ट टाइम एवञ्च फुल टाइम जनाः सन्ति तेषां कृते तु सिद्धान्तकौमुदीम् आरभ्य क्रमेण परिभाषेन्दुशेखरः इत्यादि यत् तेनाल्यां वा अहमदनगरे वा सिलबस् वर्तते तयैव रीत्या 6 वत्सरेषु समापयितुमेव तत्र प्रयासः क्रियते, ये फुल टाइम पार्ट टाइम। एवं च फुल टाइम जनाः ये वर्तन्ते तेषां कृते तु सुलभतया नाम तत्रैव स्थित्वा गृह्णन्ति इति कृत्वा प्रमेयस्य गूढावबोधः सम्भवति, परं पार्ट टाइम जनानां तावत् शीघ्रं न भवति इत्येतावानेव तत्र विशेषः भवति। एवञ्च ये बेसिक कोर्स इति शास्त्र बेसिक कोर्स इति यद्वर्तते तत्र तु इदं यथा वेदान्तप्रक्रियाः पाठ्यन्ते प्रत्यक्षप्रक्रियादिकं तया रीत्या एव धातुः नाम कः, एवञ्च भवति इति अस्माभिः प्रयुज्यते, रामः इति प्रयुज्यते इति अनेके शब्दाः सुलभाः शब्दाः अस्माभिः संस्कृतभाषणे सामान्यतः प्रयुज्यन्ते। ते शब्दाः ये वर्तन्ते ते कथं व्युत्पन्नाः इति पाठ्यते। किञ्च तत्र धातु समासः नाम कः इति पाठ्यते, कारकं पाठ्यते। एवं च तेन सह एव सन्धिप्रकरणं पाठ्यते। सन्धिप्रकरणम् एकं पाठ्यते, अन्यत् सर्वं तु तत्र तत्र विद्यमानाः प्रक्रियाः चित्वा अस्माभिः यत् सुलभतया बोधयितुं शक्यते तादृश्याः प्रक्रियाः चित्वा पाठनं शास्त्र बेसिक्स् कोर्स् मध्ये क्रियते। अन्येषां तु क्रमेण ग्रन्थपाठनमेव भवति, तत्रैव च तत्सर्वमपि अवश्यम् आगमिष्यति। अतः व्याकरणमीमांसाशास्त्रयोः एवं चिन्ता अस्माभिः कृता वर्तते। तया एव रीत्या नाम यथा न्यायवेदान्तयोः सभाः भवन्ति तया रीत्या पाठशालायामेव पाठशालापक्षतः एव अस्माभिः व्याकरणमीमांसयोः कृते अपि तस्मिन्नेव तस्यामेव सभायाम् अवकाशः कल्प्यते। एवञ्च यदि अन्यत्रापि अवकाशः अस्ति, तत्र च कश्चित् वक्तुं समर्थः अस्ति, तर्हि तत्रापि प्रेष्यते, सभादिषु वाक्यार्थादिकं वा अथवा अनुवादार्थं वा प्रेष्यते इति व्याकरणमीमांसयोः विषयः एवं चिन्तितः वर्तते इत्युक्त्वा अहं विरमामि। इतोपि एकं तत्र वक्तुम् इच्छामि। सर्वेपि पाठाः अनुवादपूर्वकाः एव भवन्ति इति अनुवादे अस्माकं कश्चन आग्रहः वर्तते। तस्मात् यथा पाठनम् इति गुरोः दायित्वम् अस्ति तथैव शिष्यस्यापि अनुवादकरणम् इति एकं दायित्वं भवति। तत्र च पृथक् पृथक् सामर्थ्यानुरोधेन कथं कथम् अनुवादः कारणीयः इति यः अध्यापकः सः तत्काले निश्चित्य छात्राय वदति। तस्मात् अपि प्रणाली किं कोर्स् त्रयेपि अनुवाद पुरस्सरः एव पाठः भवति। यद् शास्त्र बेसिक कोर्स् वर्तते तत्रापि अनुवादः इष्यते, तथा च अनुवाद पुरस्सरं यः विषयः इष्टकाले समाप्यते तादृशः एव विषयः अस्माभिः पाठ्यते इति। एवञ्च इतोपि एकं वक्तव्यमित्यासीत्, तत्र फुल टाइम एवञ्च पार्ट टाइम इत्युक्तौ ये पाठशालायामेव पठितुम् आगच्छन्ति, ऑनलाइन जनानां विषये इयं चिन्ता न, पाठशालायामेव ये पठितुम् आगच्छन्ति ते तु संस्कृतम् अज्ञात्वा आगच्छन्ति चेदपि पाठशालायां स्थित्वा एव तेषां संस्कृतज्ञानं भवति। परम् ऑनलाइन यद् कोर्स् वर्तते अस्माभिः शास्त्र बेसिक्स् कोर्स् वा अथवा पार्ट टाइम अपि ये ऑनलाइन कर्तुम् इच्छन्ति
तेषां कृते तु येषां संस्कृतज्ञानं वर्तते तेषां कृते एव पाठनीयम् इति अधुना चिन्ता वर्तते। यथा यथा च अस्माकमपि तत्र सामर्थ्यं वर्तते, संस्कृतपाठनादिकमपि कर्तुं शक्यते इति यदि अस्माकं सामर्थ्यम् आगतं तर्हि संस्कृतपाठोऽपि आरब्धुं शक्यते अग्रिमकालेषु। परम् अधुना तु एतावदेव अस्माभिः चिन्तितं वर्तते यत् आन्लैन् ये आगच्छन्ति छात्राः तेषां कृते संस्कृतज्ञाः ते छात्राः संस्कृतज्ञाः एव भवेयुः इति। अन्यथा तेषां भाषाज्ञानाभावे तत्र अस्माभिः तेषां ग्रहणं जातं वा न वा इति सम्यक्तया आन्लैन् माध्यमेन अथवा आन्लैन् माध्यमेन ग्रहणं न कर्तुं शक्यते। अतः अनुवादादिषु तेषां कदाचित् श्रमः भवेत्, किञ्च ग्रहणेपि श्रमः भवेत् इति कृत्वा आन्लैन् छात्राः संस्कृतज्ञाः भवेयुः। ये पाठशालायामेव आगत्य पठन्ति ते संस्कृतं न जानन्ति चेदपि अत्र आगत्य सर्वैः सह व्यवहारादिकं कृत्वा स्वयमेव दायित्वं स्वीकृत्य संस्कृतं पठेयुः इति एकं वक्तव्यम्। धन्यवादः महोदय, विद्याधीश महोदय. So now anybody has any clarifications, questions or suggestions? Please go ahead. हाँ, प्रणमामि. ध्वनि रवः श्रूयते वा? आम्, श्रूयते। श्रूयते। केवलं तदेव प्रष्टव्यमासीत् कि इदानीं ये ऑनलाइन पठितुकामाः सन्ति कदाचित् व्याकरणं न्यायम् उभयमपि पठितुम् इच्छन्ति, तर्हि तेषां समयादिकं किं भविष्यति? पुनश्च पृथक्तया तत्र फॉर्म इत्यादिकं पूरणीयं वा? पुनः वाट्सएप माध्यमेन किं भिन्नतया एव तेषां समूहः निर्मास्यते वा? तदेकवारं समूहे एव विलिख्य सूचयन्तु अथवा अत्रैव एकवारं। आम्, तद्विषये समूहे अस्माभिः विलिख्य सूच्यते कथं कथं भवति इति। पुनः न्यायशास्त्राय तत्र बेसिक् रूपेण तत्र किं तर्कसङ्ग्रहादीनाम् अध्ययनम् अपेक्षितं वा किं वा? तथा न, इदानीं न्यायशास्त्रं यदि सम्पूर्णं पठ्यते तर्हि अध्ययनस्य आवश्यकता नास्ति। सामान्यतः यदि बेसिक कोर्स मध्ये प्रवेशः अपेक्षते चेत् संस्कृतं ज्ञायते चेत् पर्याप्तम्, अन्यस्य आवश्यकता नास्ति। ग्रन्थाध्ययनं पूर्वं नापेक्षते। एवं। नमो नमः आचार्यः, श्रूयते वा? परिचयमपि ददातु महोदय। दुबैतः अर्वीकरः नागपुरतः वदामि अस्मि। यत् शास्त्र बेसिक् कोर्स् वर्तते, अस्मिन् कोर्स् मध्ये परीक्षा कथं भविष्यति? अधुना कथमस्ति, एकवत्सरपर्यन्तं तत् कोर्स् अस्ति इति नाम चतुर्ष्वपि शास्त्रेषु प्रमेयपाठः कर्तव्यः इति, न्याये व्याकरणे मीमांसायां वेदान्ते च इति। अतः एकवत्सरात्मकं तत् कोर्स् भवति। तत्र प्रत्येकं ग्रन्थस्यापि परीक्षाः भवन्ति तद्ग्रन्थपठनोत्तरं। तेन सह यदा एकवत्सरस्य तत् कोर्स् समाप्यते तदनन्तरं चतुर्णामपि ग्रन्थानाम् अथवा यथा कथं चतुर्णामपि ग्रन्थानाम् इत्येव अभीष्टं सर्वेषां, नाम चतुर्णामपि प्रमेयग्रन्थानां मिलित्वा एका परीक्षा स्वीक्रियते। परीक्षां स्वीकृत्य यथा यथं दत्तानुभवाचार्यैः उक्तरीत्या तत्र सर्टिफिकेट् दानं कृत्वा इदं कोर्स् समापितम् इति रीत्या सर्टिफिकेट् दीयते इति चिन्तितमस्ति। धन्यवादः। इतः परमपि आत्मानं योजयितुम् इच्छन्ति चेत् तर्हि कदा यावत् चलिष्यति इति? महोदय, इदानीं श्रूयते वा महोदय? महोदय, ये शास्त्राणि नव्य न्यायशास्त्राणि और संस्कृतशास्त्राणि एवं संस्कृतम् एव पठनीयं वा?
एक्सप्लेनेशन अन्य भाषायां दर्शनीयम् और न दत्तवती। न अधुना तु संस्कृतं ये न जानन्ति तेषां कृते हलो श्रूयते खलु? श्रूयते। तदेव पूर्वमेव श्रमः एकवारं निरूपितः। संस्कृतं ये न जानन्ति ते तत्र आन्लैन् माध्यमेन गृह्णन्ति वा न गृह्णन्ति वा अथवा विपरीतं गृहीतवन्तो वा किम् इति अस्माभिः सम्यक्तया न गृहीतुं शक्यते। यः पाठकः वर्तते सः सम्यक्तया छात्रः किम् अवगतवान् अस्ति इति नैव गृहीतुं प्रभवति। इति कृत्वा तत्र अण्डर्स्टाण्डिङ्ग् न भवति उभयो छात्रस्य पाठकस्य उभयोर्मध्ये। अतः अधुना संस्कृतपाठस्तु अधुना नैव आरब्धः अस्ति पाठशालातः। सः आगामि काले भविष्यति। परम् अधुना तु ये संस्कृतज्ञाः वर्तन्ते ते एव ऑनलाइन कोर्स जॉइन कुर्युः इति वयं प्रार्थयामः। ओके, धन्यवादः। नमस्ते, श्रूयते वा? आं श्रूयते। श्रूयते। अहं डॉक्टर स्वीटी शिंदे। अस्य शास्त्रज्ञानस्य अग्रे जीवने कार्यं वा उपयोगं कथम् अस्ति, कृपया विवृणोतु। अध्यापने वा जीवने वा? तत्र न्यायशास्त्रम् इति तु सामान्यतः वक्तव्यं चेत् न्यायशास्त्रम् इत्युक्तौ लाजिक् अस्ति, अन्यत् किमपि नास्ति। तथा च सामान्यव्यवहारे अस्माभिः कथं व्यवहर्तव्यं, किं किं ज्ञात्वा व्यवहर्तव्यम् इति एका दृष्टिः एतेन शास्त्रेण सम्पाद्यते। न्यायशास्त्रस्य अयमेव उपयोगः यत् व्यवहारः सुलभतया भवति। व्यावहारिकं प्रयोजनं यदि चिन्तनीयं चेत् इदमेव तस्य प्रयोजनम्। आध्यात्मिकं प्रयोजनं तु अन्यद् वर्तते, यतः तद्विषये इदानीं चर्चा नास्ति। आध्यात्मिकं प्रयोजनं तु मोक्षः एव अस्ति, आत्मलाभः इति यः उच्यते सः एव अस्य परमप्रयोजनभूतः अस्ति। यथा इदानीं तु किम् अस्ति लोके, मोक्ष साधनं तत्त्वज्ञानं तच्च वेदान्तैः एव भवति इत्यादि एका रीतिः प्रसिद्धा अस्ति। परन्तु अयम् एकः मार्गः अस्ति, एवमेव अन्येपि मार्गाः सन्ति। ये मार्गाः दर्शनरूपेण प्रसिद्धाः सन्ति, तदर्थम् एकं दर्शनम् इदं न्यायशास्त्रं वर्तते। तस्मात् आध्यात्मिकदृष्ट्या यदि द्रष्टव्यं, यदि पश्यामः अस्य प्रयोजनं किं, तर्हि मोक्षसाधनं किं, कथम् अस्माभिः सा परमागतिः प्राप्तव्या इति एतेन शास्त्रेण प्रतिपाद्यते। इदानीं यदि व्यावहारिकप्रयोजने आगच्छामः तर्हि अस्य व्यावहारिकं प्रयोजनमस्ति कार्यकारणभावज्ञानपूर्वकः सम्यक् व्यवहारः। कथम् अस्माभिः जीवने वर्तयितव्यं येन अस्माकम् अत्यधिकहानिः न भवति, अत्यधिकः लाभः भवति, तत् एतत् शास्त्रपठनेन ज्ञातुं शक्यते। अस्य एप्लिकेशन् इति यद् उच्यते, अस्य शास्त्रस्य एप्लिकेशन् इदं वर्तते सुलभतया निष्कृष्टः दोषरहितः व्यवहारः सः कथं कर्तव्यः इति एतत् शास्त्रज्ञानेन भवति। भाषणम् अस्माभिः कथं कर्तव्यं, कस्मिंश्चित् समुदाये वा स्वकीयकार्ये वा कथम् अस्माभिः व्यवहर्तव्यम् इति एतेन ज्ञातुं शक्यते। तृतीयं प्रयोजनमस्ति अस्य उपजीविका, जीविका साधनत्वं कथमस्ति इत्युक्तौ अध्यापनम् अस्य अग्रे कर्तुं शक्यते। अयम् एकः मार्गः अस्ति। किञ्च एतत् अध्ययन समकालम् अस्माभिः छात्रस्य योग्यतां दृष्ट्वा शैक्षणिक संस्थास्वपि तस्य प्रवेशः कार्यते। तस्मात् एतत् संप्रदाय रीत्या अधीत छात्रः यदि तादृश कलाशाला इत्यादिषु प्रविशति तर्हि तेन यः विषयः तत्र पाठ्यते
सः सुलभतया पाठयितुं शक्यते इत्यपि एकः लाभः अस्ति। तस्मात् आध्यात्मिकमपि प्रयोजनम् अस्ति, व्यावहारिकमपि प्रयोजनम् अस्ति, जीविकाप्रयुक्तमपि किञ्चित् प्रयोजनम् अस्य शास्त्रस्य वर्तते। समानं व्याकरणादिशास्त्रविषयेपि भवति। व्याकरणशास्त्रस्य प्रयोजनं किम् इति तु विद्याधीश आचार्याः एव वदन्ति, स्वयं वदन्ति। एतेन सन्तोष ज्ञातं खलु किं मया वक्तुम् इच्छते? व्याकरणशास्त्रविषये तत्र अहम् अधिकम् आध्यात्मिकप्रयोजनं वा अथवा उपजीविका वा न वदामि। यस्मात् शास्त्रम् इत्युक्तौ सामान्यतः आध्यात्मिकं प्रयोजनं सर्वदा मोक्षलाभः एव भवति। तत्र उपजीविका तु अध्यापनादिना वा अथवा शैक्षणिक पद्धत्यामपि अस्माभिः योज्यते इति कृत्वा उपजीविका अपि लब्धुं शक्यते। अतः उभय समानमेव वर्तते व्याकरणेपि इति कृत्वा तद्विषये न वदामि। परं व्यावहारिकं किं प्रयोजनं भवति इति चेत् व्याकरणम् इत्युक्तौ तस्य व्याकरणं नाम ग्रामर् इति उच्यते खलु। तर्हि अधुना यदि कश्चित् संस्कृतं सम्यक्तया ज्ञातुम् इच्छति, संस्कृतमिति एकं लिटरेचर् इति स्वीकुर्मः, तद्यदि कश्चित् समीचीनतया ज्ञातुम् इच्छति तर्हि अवश्यं सः मनुष्यः तद्विषयकं ग्रामर् जानीयादित्येव भवति। यथा अधुना कश्चित् इंग्लिश इत्यादिषु अग्रे भाषितुं प्रभवति अथवा रैटर् इत्यादि तद्विषये लिटरेचर् मध्ये सः गन्तुम् इच्छति चेत् अवश्यं सः तत्र तस्य यत् डिवैसेस् वर्तते सिमिलि इत्यादिकं तत्सर्वमपि सः स्वीकरोत्येव, तत्सर्वमपि सः पठत्येव। तया एव रीत्या अधुना संस्कृते भवता व्यवहारः कर्तव्यः अथवा तत्रैव अधुना तद्विषये भवता लिटरेचर् विषये ज्ञातव्यम् इति यदि अस्ति तर्हि अवश्यं तत्र व्याकरणम् अनधीत्य तस्य स्पष्टतया ज्ञानं न भवति। ज्ञानं न भवति इति अहं न वदामि, स्पष्टं ज्ञानं न भवति तत्र। तस्मात् व्याकरणेन तत्र व्युत्पत्तिः सम्पाद्यते, शब्दानां पदपदार्थसम्बन्धः कः इति सम्पाद्यते, नाम अस्य पदस्य अयमर्थः इति व्याकरणेन तत्र सम्पादनं नाम बोध्यते अस्माकं कृते। तस्मात् यदि युष्माभिः तत् युष्माकं संस्कृतज्ञानं सम्यक् अपेक्षते तर्हि अवश्यं व्याकरणं तत्र अध्येतव्यमेव भवति इति व्याकरणस्य प्रयोगः। प्रायः प्रश्नस्य उत्तरं लब्धम् इति मन्ये। चेत् तथा वदन्तु, अन्यत् किञ्चित् यदि प्रष्टव्यमस्ति चेत् तस्यापि उत्तरं वदामः एतद्विषये। नमस्ते महोदय, मम नाम वेङ्कटकृष्णः, अहं चेन्नै नगरे वसामि। मम प्रश्नः, अत्र न्यायशास्त्रे के ग्रन्थाः पाठ्यन्ते इति एकसामान्यम् एतद् अवगन्तुं शक्यते वा इति एव। धन्यवादः। न्यायशास्त्रे तु ये फुल् टाइम् एवञ्च पार्ट टाइम मध्ये सन्ति तेषां कृते तु तर्कसंग्रहः, दीपिका, मुक्तावली, दिनकरी, अनुमानगादाधरी एवं वादत्रयं व्युत्पत्तिवादः, प्रामाण्यवादः, शक्तिवादश्च एते सर्वेपि ग्रन्थाः पाठ्यन्ते यथाक्रमम्। ओ अस्तु महोदय, धन्यवादः। आचार्यः, पार्ट टाइम तथा फुल टाइम यत् कोर्स वर्तते तत् ऑनलाइन अस्ति वा? फुल टाइम कोर्स अस्ति, वदन्तु। फुल टाइम कोर्स यदस्ति तत् ऑनलाइन न सम्भवति। फुल टाइम इत्युक्तौ भवता सम्पूर्णदिवसः गुरुणा सह एव स्थातव्यः भवति। फुल टाइम इति यदि भवता वदति तत्तु ऑनलाइन माध्यमेन नैव सम्भवति। अतः फुल टाइम ऑनलाइन इति नास्ति। पार्ट टाइम यद्वर्तते तत् अत्रैव आगत्य पठनीयम् इति तैः पूर्वमेव अयं विभागः उक्तः। चत्वारः विभागाः तैः दत्तानुभवाचार्यैः उक्तः। एकः विभागः फुल टाइम इति, अपरः विभागः पार्ट टाइम इति। तत्रैव पार्ट टाइम मध्ये विभागद्वयं, किम् ऑफलाइन ऑनलाइन इति। यः अत्रैव आगत्य पठितुम् इच्छति सः तदपेक्षयापि ईषत् समयः अपेक्षते कस्यचित् गृहीतुं पार्ट टाइम ऑनलाइन ये पठन्ति इति पूर्वमेव तत्र विभागः कृतः अस्ति। अतः ऑनलाइन अपि पार्ट टाइम सम्भवति, श्रमः नास्ति। परं फुल टाइम तु ऑनलाइन न सम्भवति। आम्, तर्हि पार्ट टाइम कोर्स मध्ये
न्याय तथा व्याकरणमेव स्तः वा? एवं पार्ट टाइम कोर्स मध्ये न्यायं व्याकरणम् उभयमेव अस्ति, न्यायशास्त्रं इदानीं व्याकरणं। इदं द्वयं निश्चितमस्ति, अस्य पाठाः आरभ्यन्ते। आमां धन्यवादः। महोदय नमो नमः, रामनाथन अगेन। आम् पार्ट टाइम मध्ये द्वयी मीन्स डायरेक्ट एंड पार्ट एंड ध्वनि मुद्रिका सहित दोनों अटेंड कर सकते हो क्या? आम आम ध्वनि मुद्रिका भवति महोदय। नहीं नहीं, मैं क्या पूछता हूँ, अब सी व्हाट आई नाइन क्रिकेट ना व्हाट आई एम आस्किंग, हम इदानीं मुंबई नगरे वदामि, ओके, एंड पार्टली मुंबई नगरे एंड पार्टली चेन्नई नगरे वसामि, ओके, महीनात्रयं चेन्नई नगरे, महीनात्रयं मुंबई नगरे। सम्यक् न श्रूयते। न श्रूयते महोदय, but basically we will have recordings for both Shastra Basics course as well as part-time course, but there is we will leave it to the teachers to decide what to do about it. So depending on the student, if they are coming here, so they will decide accordingly, but basically the recordings will be available, but the teachers will finally decide. नमांसि, मम नाम चन्द्रमौलिः, मङ्गलूरु क्षेत्रे वसामि। मम प्रश्नः, इदानीं शास्त्रेषु धर्मशास्त्रः विभागः कुत्र भवति अथवा न भवति? श्रूयते? धर्मशास्त्रं तु पृथगेव शास्त्रं वर्तते, किंच तद् ज्ञानार्थं मीमांसाशास्त्रज्ञानम् आवश्यकम्। मीमांसाशास्त्रम् अथ च याः स्मृतयः सन्ति, स्मृतयः आचाराः ये सन्ति, ये प्रयोगाः सन्ति, तेषां ज्ञानम् आवश्यकम्। तद् यदि वर्तते चेत् तद् धर्मशास्त्रं पठितुं शक्यते। परन्तु एतेषु शास्त्रेषु मीमांसाशास्त्रस्य ज्ञानम् आवश्यकं भवति, यतः धर्मशास्त्रे एकम् उदाहरणम् उक्त्वा कश्चन न्यायः तत्र प्रतिपादितः भवति। सः न्यायः मीमांसाशास्त्रे यः निश्चितः वर्तते स एव भवति। अतः मीमांसाशास्त्रम् आधारीकृत्य धर्मशास्त्रं निर्णयाय प्रवर्तते इति। धन्यवादः। प्रणमामि। जयपुरात् अहं राकेश कुमार वदामि। महोदयः, अत्र प्रश्नः अस्ति यत् यदि ऑफलाइन तत्र गुरुकुले आगत्य पठनीयम् अस्ति चेत् कुत्र अस्ति अस्माकं गुरुकुलम् इति अहम् एकं ज्ञातुम् इच्छामि। पुनश्च तत्र एकवर्षं यावत् आगत्य पठितुं शक्नुमः अथवा तत्र 6 वर्षात्मकमेव तत्र पाठ्यक्रमः भवति इति मम प्रश्नः। पुनश्च एकः प्रश्नः अस्ति, यदि वयं ऑनलाइन माध्यमेन पठामः तर्हि का पद्धतिः तत्र भविष्यति? श्यामपट्टेन अथवा पीपीटी द्वारा अथवा व्याख्यान पद्धत्या भवन्तः पाठिष्यन्ति इति मम प्रश्नः। गुरुकुलस्य तु प्रायः गूगल मैप्स मध्ये रजिस्ट्रेशन जातमस्ति, एवं खलु? अतः तद् गूगल मैप्स मध्ये यदि दृष्टं चेत् सुलभतया ज्ञातुं शक्यते। सर्वेषां कृते वदामि। अस्तु। तत्र अस्य रजिस्ट्रेशन जातमस्ति, अतः संपूर्णम् एड्रेस् इत्यादिकं सर्वं तत्र आगच्छति। किञ्च यदि एकसंवत्सरपर्यन्तम् अत्र वासः सम्भवति, तदग्रे यदि वासः न सम्भवति तर्हि
यदि सः सर्वशास्त्रेषु बेसिक् यदि पठितुम् इच्छति चेत् तत् कोर्स् मध्ये एव स्थापयामः, श्रमः नास्ति। तदतिरिक्तकाले अन्यत् तस्मै पाठयितुं शक्यते। तत् शास्त्रे एव यद् अधिकमस्ति, गूढमस्ति तत् पाठयितुं शक्यते। तदेव अस्माभिः उक्तं, भवतां समयः एव भवताम् इन्वेस्ट्मेण्ट् वर्तते। यावान् अधिकः समयः दीयते तावत् तद्विषये अधिकम् अस्माभिः पाठ्यते इति। पुनः ऑनलाइन माध्यमेन तत्र श्यामपट्टेन पाठिष्यन्ते अथवा पीपीटी इत्यादिकं? तत्र तु पीपीटी इत्यादिकं तु न भवति। भविष्यत्, अस्तु। या साम्प्रदायिकपरम्परा अस्ति तैव परम्परया पाठ्यते। अत्यधिकम् एकः कृष्णफलको वा श्वेतफलको अत्र भवति। अस्तु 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 अस्तु, उत्तमं, धन्यवादः महोदय। अग्रे कश्चित् प्रश्नः? हरि ओम्। वृन्दावनतः हरिप्रियः वदाम्यहं। नमस्कारः। भवद्भिः सभाविषये किञ्चित् उक्तं। तत्र सभासु ते छात्राः एव योगदानं कर्तुं शक्याः, ये तु तत्र पठन्ति अथवा ये ऑनलाइन माध्यमेन पठन्ति तेपि तत्र योगदानं कर्तुं समर्थाः भविष्यन्ति। अस्मिन् विषये मम प्रश्नः अस्ति। तत्र कथमस्ति, सभाः विभिन्नाः भवन्ति। कासुचित् सभासु तत्रैव उपस्थितिः अपेक्षते, कासुचित् सभासु उभयथापि उपस्थितिः सम्भवति। तत्रैव साक्षात् उपस्थितिः अथवा ऑनलाइन माध्यमेन उपस्थितिः, तादृश्याः अपि सभाः भवन्ति। अस्मत् गुरुकुलात् तु या सभा इतः परं प्रचाल्यते तत्र तु उभयथापि उपस्थितिः अस्माकम् इष्टा वर्तते। यतः सर्वविधमाध्यमेषु ये पठन्ति तेषां सर्वेषां सभा नामका, सभायां वाक्यार्थः कथं कर्तव्यः इति परिचयः भवतु, तथा अभ्यासोऽपि भवतु इति अस्माकम् आग्रहः वर्तते। तस्मात् ऑनलाइन माध्यमेन येषां प्रवेशः सम्भवति तेषामपि प्रवेशः अस्माभिः अत्र कार्यते। अतः तादृश्याः अपि सभाः भवन्ति। किमस्ति, सभा इति विषयः सर्वेषां छात्राणाम् अभ्यासः भवतु, कथन अभ्यासः, विषयप्रतिपादन अभ्यासः भवतु इति प्रयोजनपूर्वकः वर्तते। सर्वैः छात्रैः ये अत्र तिष्ठन्ति, बहिस्थात् आगच्छन्ति, ऑनलाइन माध्यमेन वा आगच्छन्ति, सर्वेषां सभा परिचयः, सभायां विषयप्रतिपादनं, प्रश्नप्रतिवचनादिकं कथं भवति इति अभ्यासः भवतु इति उद्देश्यम् अस्माकं वर्तते। तस्मात् सर्वेषामपि सभायां प्रवेशः भवति। एकस्यां सभायां सर्वेषां यदि प्रवेशः न सम्भवति चेत् पृथक् पृथक् अस्माभिः विभागः क्रियते, पृथक् पृथक् सभाः तत्र भवन्ति। केवलं विषयप्रतिपादने कः कः विषयः भवेत् इति केवलं निर्बन्धः अत्र स्थितानां यः कथं विषयप्रतिपादनं, बहिस्थात् आगतानां कथं विषयप्रतिपादनम् इत्यंशे भवति। तत्र भेदः भवति, उद्देश्यं परं सर्वेषां कृते समानमेव अस्ति। नमस्ते। एकः प्रश्नः, यदि समय अभावे अहं बेसिक कोर्स करोमि, तदनन्तरं तु समयाभावस्य समस्या तु प्रवर्तते एव। सो तदनन्तरं कथम् अहम् अग्रे स्तरे गमिष्यामि? तत्र तु कथम व्यवस्था अस्ति, पार्ट टाइम कोर्स मध्ये एव तदग्रे व्यवस्था कल्पयितुं शक्यते। अतः इदानीं किमस्ति, इदानीं वयमपि बद्धाः स्मः, अध्यापकाः अपि, यतः अध्यापकानामपि शास्त्रान्तरपठनं प्रचलति, अतः अस्माकमपि समयन्यूनता वर्तते।
यदा यथा यथा कालः अग्रे गच्छति तथा तथा अस्माभिः इतोपि तत्र वृद्धिः क्रियते, शाखावृद्धिः क्रियते। तर्हि ये इदानीं शास्त्र बेसिक कोर्स समापितवन्तः ते यदि अग्रे पठनम् इच्छन्ति तर्हि तेषां कृते पार्ट टाइम मध्ये एव अन्यः अवकाशः कल्पयितुं शक्यते। यथा तेषां सौकर्यं भवति तथा एकं बैच निर्माणं कृत्वा पृथक्तया पार्ट टाइम कोर्स तेषां कृते पाठयितुं शक्यते। एवं चिन्तितम् अस्ति। इदानीं तु तथा कर्तुं न शक्यते, अस्माकं समयः नास्ति, वयं क्षन्तव्याः तत्र। नमस्कारः महोदय। व्याकरणशास्त्रे के ग्रन्थाः पाठ्यन्ते इति अहं किञ्चित् ज्ञातुमिच्छामि। तत्र प्रमेयग्रन्थत्वेन सिद्धान्तकौमुदी पठ्यते। तदग्रे परिभाषाविषयादिज्ञानार्थं परिभाषेन्दुशेखरः, एवञ्च कौमुद्याः सम्यक्तया ज्ञानार्थं मनोरमा, प्रौढमनोरमा एवञ्च शेखरः पठ्यते। अग्रे च भाष्यं मञ्जूषा भूषणसारः इति एतावन्तः ग्रन्थाः, एवञ्च कश्चिदंशः वाक्यपदीयस्य इत्यपि पठ्यते। धन्यवादः। तर्हि प्रायः सर्वैः अयं विषयः अवगतः स्यात् इति मन्ये। किम् अस्माभिः पाठ्यते, किञ्च तत् पाठनस्य पठनस्य वा प्रयोजनं वर्तते, कथं च पाठ्यते, कथं कथम् अत्र व्यवस्था वर्तते इति विषये प्रायः सर्वेषामपि अवगमः जातः अस्ति इति मन्ये। इतोपि यदि कश्चन प्रश्नः अतिरिक्ततया वर्तते चेत् कृपया पृच्छन्तु। नमस्ते महोदय। व्याकरण पठनार्थं संस्कृतज्ञा भवेयुः इति उक्तमासीत्। संस्कृतज्ञानं कियत् आवश्यकं? संस्कृतभारत्याः परीक्षा उत्तीर्णा वा इतोपि अधिकम् आवश्यकं वा? संस्कृतेन यदुच्यते, अधुना मया संस्कृतेन भाषणं क्रियते चेत् तस्य ग्रहणं जातं चेदलं। संस्कृतं यद्वयं भाषामहे तस्य सामान्य संस्कृतस्य ग्रहणं जातं, रामः तत्र अस्ति इत्यादि सामान्य संस्कृतस्य ग्रहणं जातं चेदलं, श्रमः न। अस्तु, धन्यवादः। नमो नमः महोदय। एकः प्रश्नः अस्ति, पृच्छामि वा? शास्त्र बेसिक कोर्स मध्ये के वर्तन्ते? शास्त्र बेसिक्स कोर्स मध्ये के पाठिष्यन्ति? पाठकौ तु उभौ एव, अहम् एवञ्च विद्याधीशमहोदयः। मया न्यायशास्त्रं वेदान्तशास्त्रं च पाठ्यते, विद्याधीशमहोदयैः मीमांसाशास्त्रं व्याकरणशास्त्रं च पाठ्यते। अस्तु, धन्यवादः महोदय। Anybody else has any other questions or clarifications? कृपया संस्कृते भाषणं कर्तुं न शक्यते इति इदं मास्तु, अन्यया भाषया अपि प्रष्टुं शक्यते, क्लेशो नास्ति। हिंदी वा इंग्लिश वा तमिल मध्ये चेत् प्रष्टुं शक्यते। मया बहवः प्रश्नाः सन्ति, किन्तु संस्कृतेन सुलभतया न वक्तुं शक्नोमि इत्यर्थे अहं तूष्णीं भवति। अत्रत्याः अध्यापकाः आयोजकाश्च हिंदी, संस्कृतम्, इंग्लिश, तमिल, कन्नडा, मराठी षट् भाषासु उत्तरं दातुं किञ्चित् समर्थाः सन्ति। उत्तमं, धन्यवादः। नमस्कारः महोदय, आचार्य। अहं शुभदा वदामि, केनडा देशतः। एकः प्रश्नः, यत् भवान् उक्तवान्
के ग्रन्थाः पाठ्यते अपि च पाठ्यन्ते अपि च किं सिलेबस् इति भवति इति एकं संक्षिप्तरूपेण किमपि गणे प्रेषयितुं शक्नोति वा? आमां तस्य प्रेषय संक्षेपरूपेण कृत्वा गणे प्रेष्यते आहत्य किं किं भवति। आमां यतः किम् अस्ति, एतावता एतावन्तः जनाः आगताः सन्ति अत्र एतत् मीटिंग मध्ये, तर्हि येषाम् आगमनम् अत्र किञ्चित् निश्चितम् इति अस्माकं प्रतीयते, तेषां कृते गणे अस्माभिः आहत्य किं किं भवति इति निश्चित्य संक्षेपरूपेण प्रेष्यते। आं महोदय, तत् बहु समीचीनं भवेत्, यतोहि भवान् बहु किमपि उक्तवान्, परन्तु तस्य ग्रहणं तु शीघ्ररूपेण न भवति अस्माकं कृते, अतः लिखितरूपेण किमपि भवति चेत् तदपि प्रेष्यते। आम्, धन्यवादः महोदय। आचार्याः श्रूयते वा? मम व्याकरणविषये प्रश्नः वर्तते। अहं शङ्खशुभ्रः अस्मि, पश्चिमवङ्गतः कथयामि। व्याकरणशास्त्रं यत् कोर्स् रूपेण भवता पाठ्यते, तत्र प्रवेशाय कीदृशी योग्यता अपेक्षते इति एकवारं श्रोतुम् इच्छामि। किं कोर्स् इति नाम शास्त्र बेसिक्स् मध्ये वा? न, व्याकरणशास्त्रं यत् पाठ्यते तत्र शास्त्रमेव फुल् टैम् एव खलु? पार्ट् टैम् इत्येव। अस्तु, तत्रापि यदि ऑनलाइन पठ्यते चेत् संस्कृतज्ञानमस्ति चेदलं, कस्यापि ग्रन्थस्य ज्ञानं नास्ति चेदपि चलति। ग्रन्थस्य पाठनार्थमेव इदं प्रवृत्तमस्ति, अतः ग्रन्थज्ञानं नास्ति चेत् श्रमः नास्ति, ग्रन्थज्ञानम् अपेक्षते इत्यपि नास्ति। यदि ऑनलाइन पठितुमिष्यते तर्हि संस्कृतज्ञानम् एकम् अपेक्षते। पार्ट टाइम मध्ये तु उभयं, नाम संस्कृतमपि न ज्ञायते, शास्त्रमपि ग्रन्थः अपि न ज्ञायते चेदपि चलति, श्रमः नास्ति। अस्तु अस्तु महोदय, धन्यवादः। नमो नमः। शास्त्र बेसिक्स् कोर्स् कृते समयः किं, प्रतिदिनं समयः किम् अस्ति इति अनन्तरं गणे प्रेषयिष्यन्ति वा? तत् बेसिक् कोर्स् निर्धारितः अस्ति। सोमवासरे प्रतिसप्ताहं सायंकाले 1 घण्टा एवं मंगलवासरे 1 घण्टा इति। इदं च कथमस्ति, या कति छात्राः सन्ति इति दृष्ट्वा तेषां विभागद्वयं कृत्वा एकस्य विभागस्य प्रतिसोमवासरं कक्षाः भवन्ति, अन्यस्य विभागस्य मंगलवासरे कक्षाः भवन्ति इति। अतः सप्ताहे एकस्मिन्नेव दिने? एवम् एवम्। आम् आम्, सप्ताहे एकवारम्। आम् आम्, धन्यवादः। नमो नमः। My name is Supriya. I'm speaking from Mumbai. Acharyas, when is this course going to start or begin? What is the plan as of now? So the Shastra basic course will start from 18th of this month, next Monday, and the full-time and part-time courses will begin from 18th of next month, May. Okay. And also, as per the message sent on the group, there's an interview also, or there's a conversation also which is lined up with the students who are interested. Yes, So, yes. when is that the plans, please? That's from tomorrow. Yeah. So basically, we are planning for that over the next 4 days, April 14th to April 17th. Okay. India time, evening India time. Okay. Dhanyawad. प्रश्न में हेलो। हाँ,
इतोपि कश्चित् प्रश्नः अस्ति वा? एकः प्रश्नः अस्ति, पृच्छामि वा? संस्कृतेन अहं सरलतया वक्तुं न शक्नोमि, किन्तु अहं श्रुत्वा जानामि, सम्यक् जानामि. If I want to enroll for a part-time course for Nyaya Shastra or Vyakaran Shastra, can I enroll if I can understand what you're speaking, but I can't respond immediately in the same language? Is that something that can be done? Shastra basics तो हम कर्तुम् इच्छामि, न्यायशास्त्र वा व्याकरणशास्त्र अहं कर्तुम् इच्छामि, तेन अहं सरलतया संस्कृतं न वक्तुं शक्नोमि, किन्तु अहं श्रुत्वा काय म्हणतो आपण समजू शकते तुम्ही जे बोलता ते. I understand what you're saying, I can comprehend, but I can't speak the same way. So if I want to enroll myself for either of the part-time courses, am I eligible for it? यदि अतिरिक्तं किमपि तदर्थं क्रियते चेत् उपयोगाय एव अस्ति तत् भवत्याः कृते तत् कर्तुं शक्यते, परन्तु तद् न कृतं चेदपि अस्माकं श्रमः नास्ति, वयं तथा अभ्यासं कारयामः. तदेव अस्माभिः उक्तम्, अनुवादपूर्वकः एव अयं पाठः प्रचलति. तस्मात् अनुवादकरणार्थं भाषणस्य अभ्यासः स्वयं कर्तव्यः भवति, तेन क्रमेण सम्यक्तया भाषणम् आगच्छति, क्लेशो नास्ति. अस्तु अस्तु, धन्यवादः. बेसिक कोर्स मासत्रयम् अस्ति वा एकवर्षपर्यन्तम्? एकवर्षपर्यन्तम् अस्ति. 4 ग्रन्थाः सन्ति इति कारणात् एकः ग्रन्थः मासत्रयपर्यन्तम् एवं निर्धारणं कृतमस्ति. अप्रोक्सिमेट्लि 12 क्लासेस् एकस्य ग्रन्थस्य इति. Namo Namaha. My name is Shilpa. I'm also speaking from Mumbai. I just wanted to know, in that case, suppose if I'm able to understand Sanskrit, but if Anuvad, I'm not able to speak properly in Sanskrit, should the Anuvad be given in Sanskrit only? Okay, so in that case, we can exist for some time, but the responsibility is of student. The student is responsible for a good anuvad. Okay. So you have to do some extra work. That's okay. Thank you. पाठाः सर्वे संस्कृते एव भवन्ति. संस्कृतातिरिक्तभाषायां पाठाः न भवन्ति. पाठाः संस्कृते एव. अतएव अस्माकं बेसिक रिक्वायरमेंट मध्ये संस्कृतपरिचयः, संस्कृतेन भाषणम् अथ च संस्कृतज्ञानम् अवगमः, इदम् उभयम् अस्माकं बेसिक क्राइटेरिया अस्ति. Okay, thank you. Okay, then I think we can conclude the session. So for the admission discussion, I have sent out individual messages. So please respond to those so we can set up those discussions. धन्यवादः. धन्यवादः. धन्यवादः महोदय. धन्यवादः महोदय. धन्यवादः महोदय. धन्यवादः.